ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వరః. గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. అథ ధ్యానం. పీతాంబరం करविराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधा सहायमति सुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. ओम नमो भगवते वासुदेवाय. ओम श्री कृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयम्. दशमः स्कन्दः तृतीय भागः. अथ पञ्चाशत्तमं दशकं वत्सासुरवधवर्णनं बकासुरवधवर्णनं च. तरलमधुकृद्वृन्दे वृन्दावनेथा मनोहरे पशुपशिशुभिः साकौ वत्सानुपालनालोलुपः हलधर सखो देवा श्रीमन्विचेरिता धारयन् गवर गवलमुरली वेत्रन्नेत्राभिरामत्तनुद्युतिः विहित जगति रक्षल्लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वौ वृन्दावने त्वयि पावने. किमिव न बभौ सम्पूरितन्तरुवल्लरे सलिलधरणी गोत्रक्षेत्रादिकं कमलापते. विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलामूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यौ वत्साकृतिं त्वमुदैक्षताः. रभसविलसत्पुच्छौ विच्छयातोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः कुवचन महावृक्षे चक्षेऽपि तक्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतन जवुक्षणक्षोणिरुहक्षतः कानने. दिवि परिमिलद्वृन्दवृन्दारका कुसुमोत्करैः शिरसि भवतो हर्षाद्वर्षन्ति नामा तदा हरे. सुरबिलतमा मूर्ध्वन् कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति धनुजक्षेपणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरसो यन्नूनं समेति शनैरिति. क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षमासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम्. पिबति सलिलं गोपौ व्राते भवन्तं विद्रुतः स किल निखिलन्नग्निप्रख्यं पुनर्धृतमुद्वमन् दलयितुमगात्रोट्यः कोट्या तदासु भवान् विभो कलजनभिदा चुञ्चुश्चञ्चु प्रगृह्य ददारतम्. सपदि सहजां सन्द्रदुष्टौ वामृतां खलु पूतना मनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयैयाते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दौ वृन्दावनाद् गृहमय्यथाः. ललितमुरलीनादन् दूरन्निशम्या वधूजनैः त्वरितमुपगम्य राधारूढामोदमुदीक्षितः जनित जननी नन्दानन्दः समीरणमन्दिरप्रथितवसते शौरे दूरी कुरुष्व ममामयान्. इति श्रीमन्नारायणीये वत्सासुरवधवर्णनं बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तं. नारायणाखिलगुरो भगवन्नमस्ते.
नारायणाखिल गुरो भगवन्नमस्ते। अथ एकपञ्चाशत्तमं दशकम् अघासुरवधवर्णनम्। कदाचनाव्रजशिशुभिः समं भवान् वनाशने विहितमति प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदिशजे मनैः विनर्यतस्तव चरणाम्बुजद्वयात् उदन्ति तन्त्रिभुवनपावनं रजः महर्षयः पुलकधरैकलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत् विरलाशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तने भयानकः सपदि शयनाकाकृतिः महाचला प्रतिमतनोर्गुहानिभप्रसारितप्रथितमुखस्य कानने मुखोदरौ विहरण कौतुकाद्गताः कुमारकाः किमपि विदुरगे त्वयि प्रमादतः प्रविशति पन्नगोदरम् क्वथ तनौ पशुपकुले सवात्सुके विदन्निदन् त्वमपि विवेशितः प्रभो सुहृज्जौ विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुटति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ क्षणौ दिवि त्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो महत् विनर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नृतुरथो जगुःसुराः सविस्मयै कमलभवदादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवनतानुत भोजनोत्सवम् विषाणिकामपि मुरलीनितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहसयन् कलवचनैः कुमारकान् बुभोजितत्रिदशगणैर्मुदानुतः सुखाशनं त्विह तव गोपमण्डले मखाशनत्प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् इति अघासुरवधवर्णनं नाम एकपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ द्विपञ्चाशत्तमं दशकं ब्रह्मकृतवत्सापहारवर्णनम्। अन्यावतारनिकरेष्वनिरीक्षितन्ते भूमातिरेकमभिवेक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमना स परोक्षभावं निन्येत वत्सकगणान् प्रवितत्य मायाम् वत्सान्नवीक्ष्य विवशे पशुपूत्करे तान् आनेतु काम इव धातृमतानुवर्ते त्वं सामि भुक्तकबलो गतवांस्तदाने भुङ्क्तांस्तिरोधितसरोजभवः कुमारान् वत्सायितस्तदनु गोपगणायितस्त्वं शिक्यादिभाण्डमुरलीगवलादिरूपः प्रग्वाद्विहृत्य विपिनेषु चिराय सायं त्वं माययात बहुधा व्रजमाययाथ त्वामेव शिक्य गवलादिमयं दधानः भूयास्त्वमेव पशुवत्स कबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरौ वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनं प्रीत्यै ययुर्न कियति वनिताश्च गावः एवं प्रतिक्षण विजृम्भित हर्षभार निःशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातन वत्सपालान्
दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगेन्द्रभोगशयनानयनाभिरामान् लीलानिमीलितदृशः सनकादियोगे व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमान् निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूवित तदा कपलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वा नत्वा न च नूतवति धातरि धाम याते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिप विभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सापहारवर्णनं नाम द्विपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रिपञ्चाशत्तमं दशकं धेनुकासुरवधवर्णनम्। अतीत्य बाल्यान् जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृते वर्तिनः तदेव देवारभतास्तदा यत् कदापि रामेण समौ वनान्ते वनाश्रियौ वीक्ष्य चरन् सुखेन श्रीदामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालतालिनिवहे त्वदुक्त्वबलेन दूतेत बलेन दोर्भ्यां मृदुः करश्चाभ्यपततुस्पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धैनुकपालनेऽहं कथौ वदन् धैनुकमध्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वं तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिघ्नति त्वयत जम्बुकौघं सनामकात्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धौ व्यधितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैनुतस्त्वं सत्यं फलं जातमिहेतिहासे बालैः समन्तालफलान् भुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागः खलु बालकैस्त्वम् हतो हतो धेनुक इत्युपेतः फलान्यदधिर्मधुमराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् इति श्रीमन्नारायणीये धेनुकासुरवधवर्णनं नाम त्रिपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुःपञ्चाशत्तमं दशकं कालियस्य यमुनाहृदे निवासस्य कारणवर्णनम्। तत्सेवोत्कसौभभिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशब्दं तपस्यन् मेनौ व्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहन्तं संक्षुधं तृक्षसूनुं मेनं कञ्चिज्जक्षतल्लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तुन् भोक्ता जीवितं चापि मोक्त तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधत्वत्पदाम्भोजभाज पक्षक्षिप्तः सद्दुरपाम्पयोगात्
घोरे तस्मिन् सूरजा नीरवासे तीरे वृक्षा वीक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्याद्रन्त्वन्नमस्ते न जातम् काले तस्मिन्नेकदा क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वयुद्धामा ग्रीष्म भीष्मोष्मतप्ताः गोपालौ व्यापिबन् क्ष्वेलतोऽयं नश्यज्जीवान् विच्युतान् क्ष्मातले तान् विश्वान् पश्यन्नच्युत त्वन्दयार्द्रः प्राप्योपान्तं जीवयामासीथद्रा पीयूषभूर्वर्षिभिः श्रीकटाक्षैः किङ्किञ्जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् प्रभावाः गावश्चैव लब्धजीवाः क्षणेन स्फीतानन्दस्त्वाञ्च दृष्ट्वा पुरस्तात् द्राग्वभ्रुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चयोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दे इत्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात् पायावायुगेहाधिनाथ इति श्रीमन्नारायणीये कालियस्य यमुनारदे निवासस्य कारणवर्णनं नाम चतुष्पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चपञ्चाशत्तमं दशकं कालीयनर्तनवर्णनम्। अथ वारिणिघोरतरं फणिनं प्रतिवारयितुं कृतर्दि भगवन् द्रुतमारिततीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा ह्रदवारिणि दूरतरन्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतः गुरुभारविकम्पि विजृम्भिजल परिमज्जयति स्म धनुष्शतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभितभ्रमितोदरवारिनिनादपरैः उदकादुदगादुरगाधिपति त्वदुपान्तमशान्तरुषान्दमनाः फणशृङ्गसहस्रविनिस्मृमरज्ज्वलदग्निकणोग्रविशाम्भुधरम् पुरतः पणिनं समलोकयथाः बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविशश्वसनोष्मभरः स महाभुजगः परिदश्य महन्त भवन्तमनन्तबलं समवेष्ट यदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेप्य निमित्तशतं समुदीक्ष्य गता यमुना पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवातुदगम्यतः सजुषा भवत अधिरुह्य ततः फणिराजपणाननृते भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्क्वणितम् जरुषुः पशुपास्तु मुर्मुनयः ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात् इति श्रीमन्नारायणीये कालीयनर्तनवर्णनं नाम पञ्चपञ्चाशत्तमं दशकं समाप्तम्।
नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डलः सुचिरमेशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते। नमति यद्यन्मुष्य शिरोहरे परिविहाय तदन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरता करतालमनोहरम्। त्वदवभग्नविभुग्नपणागणे गलितशोणितशोणितपाथसे फणिपतावसदीति सन्नताः तदबलास्तव माधव पादयोः। अयि पुरैव चिराय परिश्रुतत्वदनुभावविलीनरुदोहिताः मुनिभिरप्यनवापपतैस्तवैः नुवुरीश भवन्तमयन्त्रिकम् फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा। फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधि मध्यगं फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम्। फणिवधूजन दत्तमणिव्रजौ ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रतैः समगता स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुरुरुन्ध समन्ततः प्रबुद्धितानत पालय पालये तुदयदार्तरवान् पशुपालकान् अवितुमाशु पपात महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हरे हरे दुरितैः सह मे गदान्। इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनम्। रामः सकः क्वापि दिने कामद भगवन् गतो भवान् विपिनम् सूनुभिरपि गोपानां धेनुभिरवसंवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरौ वृन्दावनाश्रियौ विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्य प्रलम्ब नामा प्रलम्ब बाहुं भवन्तमापेदे जानन्यप्प विजानन्निव तेन समन्निबद्ध सौहार्दः वटनिकटे पटुपशुवौ वाव्यद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुन् दैत्यं त्वद्बलगत्मन् मन्वमान्यथा भगवन् कल्पिता विजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमधत्ताः पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभुमन् बालेषु वहत्सु वाह्यमानेषु रामा विजितः प्रलम्बः जहारतन्दूरतो भवद्भीत्या त्वद्दूरङ्गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् तद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोतुः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या
वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्घितप्रेम्णा तावन्मिलोतोर्यवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालौ विहाय सद्यः लोलाम्बरुचे हरे हरेः क्लेशान्। इति श्रीमन्नारायणीये प्रलम्बासुरवधवर्णनं नाम सप्तपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टपञ्चाशत्तमं दशकम्। गोपानां दावाग्निमोक्षवर्णनम्। त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवैस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमीशाम्बुभूः अनधिगत निधाग क्रौर्य वृंदावनन्तात् बहिरिमुपयाताः काननन्देन वस्ताः तव विरह विषण्णा ऊष्मल ग्रीष्मताप प्रसर विसर दम्भा स्याकुलान् स्तम्भमापुः तदनु सह सहायै दूरमन्विष्य शौरे गलित सरणि मुञ्जारण्य सञ्जात खेदम् पशुकुलमभवीक्ष्य क्षिप्रमाणे तु मारात् त्वयि गतवति हि सर्वतोऽग्रिजृम्भे सकलहरिति दीप्ते घोरम्भाकार भीमे शिखनि विहत मार्ग अर्धदग्धायि वार्ताः अहह भुवन बन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वन् तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाच मीलताक्षेषु तेषु क्वनुदवदहनोऽसौ कुत्र मुञ्जाटवी सा सपदि ववृतिरेते हन्त भाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाटलादिप्रसवनिकरमात्रग्राह्य गर्मानुभावे त्वयि विमुख विमोचैस्तापभारौ वहन्तं तव भजन वदन्तः पङ्कमुच्चोषयन्तं तव भुजववदुदञ्चत् भूरि तेजः प्रवाहं तपसमय मनैषीर्यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुलस्तुल्यभाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षादौ वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टन् त्वाङ्गरिष्टं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारे स्फुटकुटजकदम्ब स्तोम पुष्पाञ्जलिं च प्रविदधनुदिभेजे देव गोवर्धनोऽसौ अथ शरदमुपेतं ताम्भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। इति श्रीमन्नारायणीये गोगोपानादावाग्निमोक्षवर्णनं नाम अष्टपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनषष्टितमं दशकं वेणुगानवर्णनम्। त्वद्वपुनर्वकलया कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसः क्रमात् वादिलोकनरतास्ततस्ततः गोपिकास्तव नसे हिरे हरे काननोपगतिमर्म्य हर्मुखे निर्गते भवति दस्तदृष्टयः
त्वद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे पादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणधुतखेचरीकुलं निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकव्यजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलम् तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः केचरिकगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्य धन्यमिति नन्वमानयन् आपिबेयमदरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत्याकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्तमङ्गनाः चित्तयो जनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तवा जायते हि स्वभावात् क्षोपयो यत्नतः स्यान्नवा स्यात् तासां त्वेकं त्वद्दयल्लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश इति श्रीमन्नारायणीये वेणुगानवर्णनं नाम एकोनषष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्टितमं दशकं गोपीवस्त्रापहरणवर्णनम्। मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुना तटसीं निसैकतीं तरलाक्ष्यो गिरिजां समार्चिचन् तव नाम कदा रथः समं सुदृशः प्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहि तत्ताः तरलाक्षीरभिवीक्ष्यता भवान् करुणा मृदुलो नदीतटं समयासीतदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जनखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननस्वतः वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहः विटपन् त्वं तरसाधिरूढवान् इह तावदुपेत्यनीयतां वसनौ वसुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ब्रुवते व्यामुमुहे वधूजनैः अयि जीव चिरं किशोरनः तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजे क्षणत्युदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा विदितन्ननुवो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदायित्यबलस्त्वमूचिवान् उपकर्ण्य भवन्मुखमच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहन् गताः इति नन्वनुगृह्य वल्लवीः विपनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिम् इति श्रीमन्नारायणीये गोपीवस्त्रापहरण वर्णनं नाम षष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ एकषष्टितमं दशकं
यज्वपत्युद्धरणवर्णनम्। ततश्च वृन्दावनतोऽति दूरतः वनं गतस्त्वं खलु गोपगोकुलैः। हृदन्तरे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रहणाग्रहौ वहन्। ततो निरीक्ष्य शरणे वनान्तरे किशोरलोकं क्षुदितं तृषाकुलम्। अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयो दिदिवियाचनायतान्। गतेष्वतोतेष्वभिधाय ते विदां कुमारकेष्वोदनयाचिषु प्रभो। श्रुतिस्थिरा आप्यभिविन्युरश्रुतिं न किञ्चिदोचुश्च महीसुरोत्तमाः। अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु। चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते। निवेदयद्वं गृहिणी जनाय मां दिशेयरुन्नं करुणाकुलायिमाः। इति स्मितार्द्रं भवतेरिता गताः ते दारकादारजनय्य याचिरे। गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः। चिरन्धृतस्त्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः। विलोलपिञ्चञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते। निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः। तदा च काचिद्वधुपागमोद्यत गृहीतहस्ता दयितेन यज्वन। तदैव सञ्चिन्त्य भवन्तमञ्जस विवेश कैवल्यमहो कृतिन्यसौ। आदाय भोज्याननुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयो जतिर्गृहम्। विलोक्य यज्ञाय विसर्जयन्निमाः चकर्त भर्तॄन् पिता स्वगर्हणान्। निरूप्य दोषन् निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः। प्रबुद्ध तत्त्वै स्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान्। इति श्रीमन्नारायणीये यज्वपत्युद्धरवर्णनं नाम 61तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ 62तमं दशकम् इन्द्रयागविघातवर्णनम्। कदाचित् गोपालान् विहितमकसंभारविभवान् निरीक्ष्य त्वं शौरे मगमदमुध्वंसितुमनाः। विजन्ननप्येतान् विनय मृदु नन्दादिपशुपान् अपृच्छः को वायं जनक भवता मुद्यम इति। बभाषे नन्दस्त्वां सुतननु विधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं। नृणौ वर्षायत्तन्निखिलमुपजीव्यं महीतले विशेषदस्माकं तृणसलिलजीवा हि पशवः। इति श्रुत्वा वाचं पितुरै भवानाः सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत्। अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षात् किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यै यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचल भर्त्रे समुचितः। सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाः क्षितितले ततस्तेऽप्याराध्या इति जगदि तत्त्वं निज जनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमदरुच्चैः क्षितिभृते। व्यधुः प्रादक्षिण्यं सुभृशमना मन्नादरायुताः त्वमादः शैलात्मा बलिमखिलमाभीरपुरतः। अवोच शैवन्तान् किमिह विततं मे निगदितं
गिरीन्द्रो नन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्राद्विषि च कुपिते रक्षितुमलं समस्तान्नित्युक्ता जहृषुरखिला गोकुलजुषः परिप्रीता यातः खलु भवदुपेता व्रजजुषः व्रजैयावत्तावन्निजमकविभङ्गन्निशमयन् भवन्तं जानन्यप्यधिकरजसा क्रान्तहृदयः न सेहे देवेन्द्रस्त्वदुपरिचितात्मोन्नतिरपि मनुष्यत्वै यातो मधुभिदपि देवेष्वविनयं विधत्ते चेन्नष्टस्त्रिदश सदसां कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतः कस्य श्रियमिति प्रवृत्तास्त्वां जेतुं स किल मघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहीहन्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्तेऽन्यन्तर्दहनमरुदादैरविसतः भवन्माया नैव त्रिभुवनपते मोहयति कम् सुरेन्द्रक्रुद्धश्चेद्विजरुणकुलाय शैलकृपयाप्यनान्तं कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिबिदति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान् इति श्रीमन्नारायणीये इन्द्रयागविघातवर्णनं नाम द्विषष्टितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिषष्टितमं दशकं गोवर्धनोद्धरणवर्णनम् ददृक्षिरे किल तत्क्षणमक्षतं स्तनितजृम्भितकम्पितदिक्तटाः सुषुमया भवदङ्गतुलाङ्गताः व्रजपदोपरिवारिधरास्त्वया विपुलकरमिश्रैस्तो यधारा निपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतानः पाहि पाहीति तेषां वचनमजित शृण्वन् मा बिभेत्येत्यभाणिः कुलैः खलु गोत्रो दैवतन् गोत्रशत्रोः विहितमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव गोवर्धनाद्रिं त्वरितमुदमुमलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोददृस्तास्य तावत् शिखतिलमृदुदेशे दूरतो वारितापे परिकिर परिमिश्रान् धेनुगोपानधस्तात् उपनिदधदत्तात् हस्तपद्मेन शैलं भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सुविधमिलितधेनो रेकहस्तेन कण्डूयति सति पशुपाला स्तोषमैषन्त सर्वे अतिमहान् गिरिरेश तु वामके करसरोरुहितं धरते चिरं किमिदद्भुतमन्द्रिबलन्विते त्वदवल्लोकिभिराकति